श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपयाविष्ट मश्रुपूर्णाकुलेक्षणम्। निषीदन्तमिदं वाक्यमुवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वा कश्मलमिदं विषमे समुपस्थितम्। अनार्यजुष्टमस्वर्ग्य मकीर्तिकरमर्जुन। क्लैव्यम् आस्म गमपार्थ नैतद्वयूपपद्यते। शूद्रं हृदयदौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन। इषुभिप्रति योत्स्यामि पूजार्हावरिसूदन। गुरुर्हत्वा हि महानुभावान् श्रेयो भोक्तुं भेक्षमपीह लोके। हत्वार्थकामांस्तु गुरुनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। न चैतद्विद्ध कतरन्नुगरीयो यद्वा जयेम यदि वा नु जेययु। यानेव हत्वा न जिजीविषामस्तेऽवस्थिता प्रमुखे धार्तराष्ट्राः। कार्पण्यदोषोपहत स्वभाव पृष्यामि त्वां धर्मसम्मूढचेताः। यश्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शादिमां त्वां प्रपन्ने। न हि प्रपश्यामि ममापनुद्याद् यच्छोकमुच्छोषणमिन्द्रियाणाम्। अवाप्य भूमावसपत् न मृद्यं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्तप। न योत्स्य इति गोविन्द मुक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेश प्रहसन्नीव भारत। सेनयोरुभयोर्मध्ये ऋषिदन्तमिदं वचः। श्रीभगवानुवाच अशोचानन्वशोचस्त्वं प्रज्ञावादंशभाषसे। गतासु न गतांशुश्च नानुशोचन्ति पण्डिताः। न त्वेवाहं जातु नासं न त्वं ने मे जनाधिपाः। न चैव न भविष्याम सर्वे वयं तत्परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा। तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति। मात्रा स्पर्शस्थु कौन्तेय शीतोष्ण सुख दुःखदाः। आगमापायिनो नित्यां तांस्तिथिक्षस्व भारत। यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ। समदुःखसुखं धीरं सोऽमृतत्वाय कुल्पते। नासतो विद्यते भावो नाभावो विद्यते सतः। उभयोरपि दृष्टोऽन्तस्त्वत्नयोस्तत्त्वदर्शिभिः। उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः। अविनाशी तु तद्विद्धि येन सर्वमिदं ततम्। विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्यसोक्ताः शरीरिणः। अनाशीनो प्रमेयस्य तस्माद्युद्यस्व भारत। य एनं वेत्ति हन्तारं यस्यैनं मन्यते हतम्। उभौतौ न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचिन्नायं भूत्वा भवति वा न भूयः। अजो नित्यशाश्वतोऽयं पुराण न हन्यते हन्यमाने शरीरे। वेदा विनाशिनं नित्यं य एनमजमव्ययम्। कथं स पुरुषपार्थ कं घातयति हन्तिकम्। वासं शिजीर्णानि यथा विहाय न वाणि गृह्णाति नरोपराणि। तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति न वाणि देहि। नैनं छिन्दन्ति शास्त्राणि नैनं दहति पावकः। न चैनं क्लेदयन्त्यापो न शोषयति मारुतः। अच्छेद्योयमदायोयमक्लेद्यो शोष्य एव च। नित्यसर्वगतस्थाणु प्रचलोऽयं सनातनः। अव्यक्तोऽयमचिन्त्योयमविकार्योऽयमुच्यते। तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। अथ चैनं नित्यजातं नित्यं वा मन्यसेमि।
मृतम्। तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च। तस्मादपरिहार्यर्थे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतादि व्यक्तमद्यानि भारत। अव्यक्तनिधनान्येव तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चिदेन माश्चर्यवद्वदति तथैव चान्यः। आश्चर्यवश्चैन मन्यशृणोति श्रुत्वाप्येनं वेदन चैव कश्चित्। देहि नित्यमवद्योऽयं देहे सर्वस्य भारत। तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्ममपि चाव्यक्ष न विकम्पितुमर्हसि। धर्म्याद्धि युद्धाश्रेयोऽन्यत् क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतम्। सुखीन क्षत्रियापार्थ लभन्ते युद्धमिदृशम्। अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि। ततस्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम्। संभावितस्य मरणादतिरिच्यते। भयाद्रणादुपरतं मयोसन्ते त्वां महारथः। येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम्। अवाच्यवादांश बहून् वदिष्यन्ति तवाहितः। निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महिम्। तस्मादुष्टिष्ट कौन्तेय युद्धाय कृतनिश्चयः। सुखदुःखे समे कृत्वा लाभालाभौ जया जयौ। ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि। तेषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु। बुद्ध्या युक्तवयया पार्थ कर्मबन्धं प्रयास्यसि। नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते। स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात्। व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन। बहुशाकायनन्ताश्च बुद्धयो व्यवसायिनां। यामिमां पुष्पितां वाचं प्रवदन्त्य विपश्चितः। वेदवादरतापार्थ नान्यदस्तीति वादिनः। कामात्मानस्वर्गपरा जन्मकर्म फलप्रदां। क्रिया विशेष बहुलां भोगैश्वर्यगतिं प्रति। भोगैश्वर्यप्रसक्तानां तया प्रवृतचेतसां। व्यवसायात्मिका बुद्धिसमाधौ न विधीयते। त्रैगुण्यविषया वेदा निस्त्रैगुणौ भवाज्न। निद्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान्। यावानर्थ उदपाने सर्वतः संप्लुप्तो दके। तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। मा कर्मफलहेतुर्भुर्मा ते सङ्गोस्त्वकर्मणि। योगस्थकुर्कर्माणि सङ्गं त्वक्त्वा धनञ्जय। सिद्ध्यसिद्ध्योसमो भूत्वा समत्वं योग उच्यते। दुरेण यैवरं कर्म बुद्धियोगात् धनञ्जय। बुद्धौ शरणमन्विच्छ कृपणफलहेतवः। बुद्धियुक्तो जहातीह उभेषु कृत्यदुष्कृते। तस्माद्योगाय युज्यस्व योगकर्म सुकौशलम्। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः। जन्मबन्ध विनिर्मुक्ता पदं गच्छन्त्यनामयम्। यदा ते मोहकलिलं बुद्धिर्व्यतीतरिष्यति। तदा गन्तासि निर्वेदं श्रोतव्य श्रुतस्य च। श्रुतिविप्रतिपन्नाते यदा स्थास्यति निश्चला। समाधावचला बुद्धिस्तदा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव। स्थितधिक्किं प्रभाषेत किमासीत व्रजेतकम्। श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान्। आत्मन्येवा
आत्मना तृष्टस्ति तप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनः सुखेषु विगतस्पृहः वितराग भयक्रोधस्ति तदीर्मूर्निरुच्यते यः सर्वत्राणभिस्नेहस्तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्मोङ्गानीव सर्वशः इन्द्रियाणिन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः असवर्जम रसोप्यस्य परम दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुषः सङ्गस्तेषूपजायते सङ्गात् सञ्जायते काम कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहात् स्मृतिविभ्रमम् स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तेस्तु विषयानिन्द्रियेश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्येषु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनो नुविधीयते तद्यस्य हरति प्रज्ञां वायुर्नाव मिवाम्भसि तस्माद्यस्य महाबाहो निगृह्णीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागर्ति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणमचलप्रतिष्ठं समुद्रमाप प्रवशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वान् उमांश्चरति निःस्पृहः निर्ममो निरहङ्कारस्य शान्तिमधिगच्छति एषा ब्राह्मीस्थितिं पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यावन्तकालेऽपि ब्रह्मनिर्वाणं मृष्यति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः।